जय जिनेंद्र. श्री ऋषी मंडल स्तोत्र. आद्यंताक्षर संलक्ष्यम अक्षरं व्याप्य यत् स्थितम् अग्निज्वाला समं नाद बिंदुरेखा समन्वितम् अग्निज्वाला समाक्रांतं मनोमल विशोदकं देदीप्यमानं हृदप्ते तदप्पं नौमि निर्मलम्. अहर्मित्यक्षरं ब्रह्म वाचकहं परमेष्टिनः सिद्धचक्रस्य सद्बीजं सर्वतः प्रणेदमहे. ॐ नमो रदभ्य ईशेभ्यः. ॐ सिद्धेभ्यो नमो नमः. ॐ नमः सर्वसूरिभ्य उपाध्यायेभ्यः. ॐ नमः. ॐ नमः सर्वसाधुभ्यः. ॐ ज्ञानेभ्यो नमो नमः. ॐ नमस्तत्त्वदृष्टिभ्यश्चारितेभ्यस्तु ॐ नमः. श्रेयसेस्तु श्रियेस्तेत दर्हदाद्यशटं शुभं स्थानेष्वष्टसु विन्ध्यस्तं पृथक् बीजसमन्वितम्. आद्यं पदं शिखां रक्षेत परं रक्षेत्तु मस्तकं तृतीयं रक्षेन्नेन्ने द्वे तुर्यं रक्षो नासिकाम्. पंचमं तु मुखं रक्षेत षष्ठं रक्षो घंटिकाम्. नाभ्यतं सप्तमं रक्षेत पादान्तमष्टमम्. पूर्वप्रणवतः सान्तं सरेफोद्भिः पंचशान्. सप्ताष्टदश सूर्याकान् श्रितो बिन्दुस्वरान् पृथक्. पूज्यनामाक्षराध्याः पञ्चेति ज्ञानदर्शने चारित्रेभ्यो नमो मध्ये ह्रीं शान्तसमलं कृतः. मूलमन्त्र ॐ रां ह्रीं रुं रुं हैं रैं ह्रीं रं. ॐ अस्या उषा ज्ञानदर्शनचारित्रेभ्यो ह्रीं नमः. जम्बूवृक्षधरो द्वीपः क्षारो दधि समावृतः अर्हदाध्यष्टकैरष्टकाष्ठाधीष्टैरलङ्कृतः. तन्मध्ये संगतो मेरुः कूटलक्षैरलङ्कृतः. ग्रौव्रौस्तरस्तारः तारामण्डलमण्डितः. तस्योपरि सकारान्तं बीजमध्यास सर्वगं नमामि बिम्बर्मार्ह्यन्तं ललाटस्थं निरञ्जनम्. अक्षयं निर्मलं शान्तं बहुलं जाड्यत्योज्झितं निरीहं निरहंकारं सारं सारतरं गणम्. अणुनद्धं शुभं स्फीतं सात्विकं राजसम्मतं तामसं चिरसम्बुद्धं तैजसं शर्वरीसमम्. साकारं च निराकारं सरसं विरसं परं परापरं परातीतं परं परपरात्मरम्. सकलं निष्कलं तुष्टं निवृत्तं भ्राञ्जीव्रजृतं निरञ्जन निराकारं निर्लेपं वितसंशयम्. ईश्वरं ब्रह्म संबुद्धं बुद्धं सिद्धं मतं गुरुं ज्योतिरूपं महादेवं लोकालोकप्रकाशकम्. अर्हदाख्यस्तु वर्णातः सरेफो बिन्दुमण्डितः तूर्यस्वरकलायुक्तो बहुधा एकवर्ण द्विवर्ण च त्रिवर्ण तूर्यवर्णकम्. पंचवर्ण महावर्णं सपरं च परापरम्. अस्मिन् बीजे स्थितः सर्वै ऋषभाद्यः जिनोत्तमः. वर्णैर्निर्जैर्निर्जैर्युक्तः ध्यातव्यास्तस्त्र्य संगतः. नादश्चन्द्रसमाकारो बिन्दुर्नीलसमप्रभः कलारुणसमासान्तः स्वर्णाभ्यः सर्वतोमुखः. शिरः सलिम्न इकारो विनीलो वर्णतः स्मृतः. वर्णानुसार सल्लीनं तीर्थकृन्मण्डलं स्तुमः. चन्द्रप्रभुपुष्पदन्तोः नादस्थितिसमाश्रितः बिन्दुमध्यगतौ नेमि सुव्रतो जिनसत्तमौ. पद्मप्रभवासु पूज्यो कलापदिमधिष्ठौ
शिरयि स्थिति संलिम्नौ पार्श्वमल्ली जिनोत्तमो शेषास्तीर्थकृतः सर्वे हरस्थाने नियोजितः माया बीजाक्षरं प्राप्ताश्चतुर्विंशतिर्हर्ताम् ऋषभं चाजितं वन्दे सम्भवं चाभिनन्दनं श्रीसुमतिं सुपार्श्व च वन्दे श्रीशीतलं जिनं श्रेयांसं विमलं वन्देऽनन्तं श्रीधर्मनायकं शान्तिं कुन्थुमरार्हन्तं नमिं वीरं नमाम्यहम् शैवं जिनानुनेतान् गाङ्गेयद्युतिसन्निभान् त्रिकालं नौमि सद्भक्त्या हराक्षरमधिष्ठितान् गत्रागद्वेषमोहाः सर्वपापविवर्जिताः सर्वदा सर्वकालेषु ते भवन्तु जिनोत्तमः देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभाहा तयाच्छादित सर्वांगं मां हिंसतुं पन्नगः देवदेवस्य मां हिंसन्तु पक्षिणः देवदेवस्य मां हिंसन्तु शूकराः देवदेवस्य मां हिंसन्तु सिंहकाः देवदेवस्य मां हिंसतु शृण्वृण्णः देवदेवस्य मां हिंसतु गोणसाः देवदेवस्य मां हिंसतु दृष्टिणः देवदेवस्य मां हिंसतु वृश्चिकः देवदेवस्य मां हिंसतु चित्रकाः देवदेवस्य मां हिंसतु हस्तिनः देवदेवस्य मां हिंसतु रेपलाः देवदेवस्य मां हिंसतु दानवाः देवदेवस्य मां हिंसतु खेचराः देवदेवस्य मां हिंसतु देवताः देवदेवस्य मां हिंसतु राक्षसाः देवदेवस्य मां हिंसतु मुद्गलाः देवदेवस्य मां हिंसतु कुग्रहः देवदेवस्य मां हिंसतु व्यन्तराः देवदेवस्य मां हिंसतु तस्कराः देवदेवस्य मां हिंसतुः ग्रामीणः देवदेवस्य मां हिंसतु भूमिपाः देवदेवस्य मां हिंसतु दुर्जनाः देवदेवस्य मां हिंसतु पाप्मनः देवदेवस्य मां हिंसतु व्याधयः देवदेवस्य मां हिंसतु हिंसकाः देवदेवस्य मां हिंसतु शत्रवः देवदेवस्य मां हिंसतु वह्नयः देवदेवस्य मां हिंसतु जृम्भिकाः देवदेवस्य मां हिंसतु तोयदाः देवदेवस्य मां हिनस्तु डाकिनी देवदेवस्य मां हिनस्तु राकिनी देवदेवस्य मां हिनस्तु लाकिनी देवदेवस्य मां हिनस्तु काकिनी देवदेवस्य मां हिनस्तु शाकिनी देवदेवस्य मां हिनस्तु हाकिनी देवदेवस्य मां हिनस्तु याकिनी देवदेवस्य मां हिनस्तु जाकिनी देवदेवस्य मां हिनस्तु नागिनी देवदेवस्य मां हिनस्तु जृम्भिनी देवदेवस्य मां हिनस्तु व्यन्तरी देवदेवस्य मां हिनस्तु मानवी देवदेवस्य मां हिनस्तु किन्नरी देवदेवस्य मां हिनस्तु दैवं हि देवदेवस्य मां हिनस्तु योगिनी देवदेवस्य मां हिनस्तु भाकिनी देवदेवस्य यच्चक्रं तस्य चक्रस्य या विभा तया छादित सर्वांगं सा मां पातु सदैव हि श्रीगौतमस्य या मुद्रा तस्या या भुवि लब्धयः ताभिरभ्यधिकं ज्योतिर्हन सर्वनिधीश्वरः पातालवासिनो देवा देवा भूपिटवासिनः स्वर्गासिनोऽपि ये देवा सर्वे रक्षन्तु मामितः ये वधिलब्धयो ये तु परमावधिलब्धयः
ते सर्वे मुनयो दिव्या मां संरक्षतुं सर्वदा. भवनेन्द्र व्यन्तरेन्द्र ज्योतिष्केन्द्र कल्पेन्द्रेभ्यो नमो नमः. श्रुतावधी देशावधी सर्वावधी परमावधी बुद्धिरुद्धि प्राप्त सर्वौषधद्री प्राप्तानंत वैक्रियद्री प्राप्त क्षेत्रद्री प्राप्ता क्षिम्न महान सद्धिर प्राप्तेभ्यो नमः. दुर्जना भूतवेतालाः पिशाचा मुद्गलस्तथा ते सर्वेऽप्युपशाम्यन्तु देवदेव प्रभावतः. ॐ ह्रीं श्रीश्च धृतिर्लक्ष्मी गौरी चण्डी सरस्वती जयाम्बा विजया नित्या क्लिन्नाजिता मदद्रवा. कामांगा कामवाणा च सानन्दानन्दं मालिनी माया मायाविनी रौद्री कला काली कलिप्रिया. एताः सर्वा महादेव्यो वर्तन्ते या जगत्त्रये मह्यं सर्वां प्रयच्छत्तुं कान्तिं कीर्तिं धृतिं मतिं. दिव्यो गोप्यं सुदुष्माप्यं श्रीऋषिमण्डलस्तवः भाषितस्थिरनाथेन जगत्त्राणकृतेन गः. रणे राजकुले वह्नौ जले दुर्गे गजे हरौ श्मशाने विपिने घोरे स्मृतो रक्षति मानवम्. राज्यभ्रष्टा निजं राज्यं पदभ्रष्टा निजं पदम् लक्ष्मीभ्रष्टा निजां लक्ष्मीं प्राप्नुवन्ति न संशयः. भार्यार्थी लभते भार्यां सुतार्थी लभते सुतं पितार्थी लभते वीतं नरः स्मरणमात्रतः. स्वर्णैरौप्यैपटे कास्यै लिखित्वा यस्तु पूजयेत् तस्यैवावष्टमहासिद्धिगृहे वसति शाश्वती. भुज्रपत्रे लिखित्वेदं गलके मृघ्णे वा भुजे धारितं सर्वदा दिव्यं सर्वभीतिविनाशकम्. भूतैः प्रेतैर्ग्रहैर्यक्षैः पिशाचैर्मृदगलैर्मलैः वातपित्तकफाद्रेकैर्मुच्यते नात्र संशयः. ॐ भूर्भुवस्वस्त्रिपीठवर्तिनः शाश्वताजिनः तैः स्तुत्यैर्वन्दितैर्दृष्टैः फलं ततं फलं स्मृतौ. एतद्गोप्यं महास्तोत्रं न देयं यस्य कस्यचित् मिथ्यात्ववासिनो दत्ते बालहत्या पदे पदे. आचालां कृत्वा पूजयित्वा जिनाबलिम् अष्टसाहस्रिको जापः कार्यास्ततसिद्धिहेतवे. शतमष्टोत्तरं प्रातयेः स्मरन्ति दिने दिने तेषां न व्याधयो देहे प्रभवन्ति न चापदः. अष्टमासावधिं यावत् प्रातः प्रातस्तु यः पठेतः स्तोत्रमेतन्महातेजो जिनबिम्बं सपश्यति. दृष्टे सत्यहर्तो बिम्बे भवे सप्तमके ध्रुवमः. पद्मान्मोति शुद्धात्मा परमानंद संपदा. विश्वव्यन्दो भवेत ध्याता कल्याणानि च सोश्रुतेः. गत्वा स्थानं परसोऽपि भूयस्तु न निवर्तते. इदं स्तोत्रं महास्तोत्रं स्तुतिनामोत्तमं परं पठणात् स्मरणात् जालात् पातवते पदमव्ययम्. ऋषिमण्डलनामैतत् पुण्यपापप्रणाशकमः दिव्यतेजो महास्तोत्रं स्मरणात् पठनात् शुभम्. विघ्नौघाः प्रलयं यान्ति आपदो नैव कर्हिचित्. हृदयं संहृदयः सर्वाः स्तोत्रस्याय प्रभावतः. श्रीवर्धमान शिष्येण गणभृद गौतमश्रिणा ऋषिमण्डलनामैतत् भाषितं स्तोत्रमुत्तमम्. 103 गाथा कंप्लीट.